जगदभिनविधौ पालनेया च रौद्री संहारे चापि यस्या जगदिदमखिलं क्रीडनं या पराख्या पश्यन्ति मध्यमाथो तदनु भगवती वैखरी वर्णरूपा सास्मद्वाचं प्रसन्ना विधिहरिगिरिशा राधितालङ्करोतु। इदानीं कति अवशिष्टाः? त्रयः। भवान् रामकृष्ण शिवप्रसाद अपरः नमः कणाद गौतमादिभ्यः तर्कविद्या संप्रदायकर्तृभ्यः वंशऋषिभ्यो महद्भ्यो गुरुभ्यः। छात्रकृत शास्त्र भयभंग व्यसनीनाम् अस्मद् गुरुचरणानां चरणकमलयोः प्रणामाञ्जलि पुरस्सरं सिद्धांत व्याप्ति इति विषयमादाय केचन विचाराः प्रस्तूयन्ते। दुःखपङ्क निमग्नान् उद्दिधीर्षुणा भगवता गौतमेन न्यायसूत्राणि निरमायि तत्र 16 पदार्थानां तत्त्वज्ञानात् निःश्रेयसः प्राप्तिः इति उक्तम्। एवञ्च मानाधीना मेया सिद्धिः इति कृत्वा विषयं प्रतियोगन्तव्यम् एवं भूमिका न रचनीया। चत्वारि प्रमाणानि प्रसिद्धानि तत्रापि मुख्यं प्रमाणमस्ति अनुमानप्रमाणम्। अनुमानेपि अनुमानप्रमाणस्यापि अङ्गद्वयं पक्षता व्याप्तिश्च। तत्र न्यायसिद्धान्तमुक्तावल्यानुगुणं यतोहि सिद्धान्तव्याप्तेः निरूपणम् अस्माभिः क्रियते। न्यायसिद्धान्तमुक्तावल्याम् अन्वयव्याप्तिमादाय तत्र पूर्वपक्षव्याप्तिः एवं सिद्धान्तव्याप्ति निरूपिता। तत्र पूर्वपक्षव्याप्तेः लक्षणञ्च व्याप्तिस्साध्यवदन्यस्मिन् असम्बन्ध उदाहृतः। लक्षणस्वरूपञ्च साध्याभाववदवृत्तित्वम्। अस्य लक्षणस्य केवलान्वयिनी स्थले इदं वाच्यं ज्ञेयत्वात् इत्यादौ अव्याप्तिः भवति। कथम् इति चेत् इदं वाच्यं ज्ञेयत्वात् इत्यत्र साध्यं वाच्यत्वं तदधिकरणं सकलोपि पदार्थः तदन्यः न कोऽपि प्राप्यते इति कृत्वा लक्षणस्य अग्रे संचाराभावात् अव्याप्तिः वाच्यत्वं निखिलोऽपि पदार्थः तदभावः तदभावाधिकरणं न प्राप्यते एवं वाच्यत्वाभावाधिकरणं न प्राप्यते इति कृत्वा एवं वाच्यत्वाभावाधिकरणं न प्राप्यते इति कृत्वा अव्याप्तिः भवति। इमाम् अव्याप्तिं परिहर्तुं ग्रन्थकृता सिद्धान्तव्याप्तेः निरूपणं कृतं। सिद्धान्तव्याप्तिश्च अथवा हेतुमन्निष्ठ विरह प्रतियोगिना साध्येन हेतोरेकाधिकरण्यं व्याप्तिरुच्यते इति। हेतुमतिनिष्ठा यस्य अभावस्य तत् प्रतियोगिना साध्येन हेतोः एकाधिकरण्यं व्याप्तिः इति उच्यते। लक्षणस्वरूपम् इत्थं संजातं हेत्वधिकरणवृत्ति अभावा प्रतियोगी साध्यसामानाधिकरण्यं व्याप्तिः इति। पर्वतो वह्निमान् धूमात् इत्यत्र लक्षणसमन्वयः क्रियते। हेतुः अत्र धूमः हेत्वधिकरणं पर्वतः तद्वृत्ति अभावः वह्न्यभावः ग्रहीतुं न शक्यते। घटाभावः तद्वृत्ति अभावः घटाभावः घटाभावस्य प्रतियोगी घटः अप्रतियोगी साध्यं वह्निः तत्समानाधिकरण्यं धूमे सत्त्वात् लक्षणसमन्वयः। पर्वतो धूमवान् वह्नेः इति असद्हेतुस्थले अव्याप्तिरपि नास्ति। यतोहि हेतुः अतिव्याप्तिः अपि नास्ति। हेतुः वह्निः हेत्वधिकरणम् अयोगोलकं तद्वृत्ति अभावः धूमाभावः धूमाभावस्य प्रतियोगी धूमः तदेव अस्माकं साध्यम् अप्रतियोगी साध्यं नाभूत् इति कृत्वा नातिव्याप्तिः। पूर्वम् इदं वाच्यं ज्ञेयत्वात् इत्यत्र या अव्याप्ति उक्ता आसीत् तस्याः अव्याप्तेः अपि परिहारः क्रियते। इदं वाच्यं ज्ञेयत्वात् इत्यत्र हेतुः वाच्यत्वम् इदं वाच्यं ज्ञेयत्वात् इत्यत्र हेतुः ज्ञेयत्वं तदधिकरणं घटः तद्वृत्ति अभावः पटाभावः पटाभावस्य प्रतियोगी पटः अप्रतियोगी साध्यं वाच्यत्वं
तत् सामानाधिकरण्यं गेयत्वे सत्त्वात् लक्षणसमन्वयः। परं हेत्वधिकरणवृत्ति अभावात् प्रतियोगी साध्य सामानाधिकरण्यं व्याप्तिः इति व्याप्तेः स्वरूपम् अस्माभिः स्वीक्रियते तदानीमपि तत्तद् वह्नि व्यक्ति नास्ति इत्याकारक अभावमादाय पर्वतो वह्निमान् धूमात् इत्यत्र अतिव्याप्तिः भवति, अव्याप्तिः भवति। अव्याप्तेः स्वरूपं यथा पर्वतो वह्निमान् धूमात् इत्यत्र हेतुः धूमः, हेत्वधिकरणं पर्वतः, तद्वृत्ति अभावः, महानस्य वह्न्यभावः, चत्वरीय वह्न्यम तत्तद्वह्नि व्यक्ति नास्ति इत्याकारक भावः। तत्तद् वह्निर्नास्ति एवं अभिलपनं तेन बुद्धिस्थीकृत्य एवं तत्तद्वह्नि व्यक्ति नास्ति इत्याकारक भावः। अभावस्य प्रतियोगी वह्नि एव अभूत् एवं अप्रतियोगी साध्यं नाभूत् इति कृत्वा अव्याप्तिः। अस्याः अव्याप्तेः परिहाराय ग्रन्थकृता किमपि नोक्तं, पूर्वपक्षिभिः एव अस्य समाधानं दत्तमस्ति यत् समानाधिकरणवह्निधूमयोः एव व्याप्तिः इति। तदा सति स्थानम् एतादृशं भवति पर्वतो पर्वतीयवह्निमान् पर्वतीयधूमादिति। अत्र हेतुः पर्वतीयधूमः, हेत्वधिकरणं पर्वतः, तद्वृत्ति अभावः, तत्तद्वह्निव्यक्ति नास्ति इत्याकारक अभावः। इत्याकारक अभावः ग्रहीतुं न शक्यते, यतोहि समानाधिकरणवह्निधूमयोरेव व्याप्तिः अस्ति। कीदृशः भावः अस्माकं लक्षणघटकः इति चेत् घटाभावः। घटाभावस्य प्रतियोगी घटः, अप्रतियोगी साध्यं वह्निः, तत्सामानाधिकरण्यं धूमे सत्त्वात् लक्षणसमन्वयः। परम् एतादृशलक्षणे तर्हि अपि न कापि हानिः नास्ति। मानस्य वह्नि नास्ति तर्हि मानस्य वह्नेः मानस्य वह्न्यभावस्य प्रतियोगी मानस्य वह्निः, अप्रतियोगी साध्यं पर्वतीय वह्निः अस्ति इति कृत्वा तत्सामानाधिकरण्यं पर्वतीय धूमे सत्त्वात् लक्षणसमन्वयः। इदानीम् अनुमानाकारः कः भविष्यति? पर्वतः पर्वतीय वह्निमान् पर्वतीय धूमात्। पर्वतीय धूमे व्याप्तिर्गृहीता वा? न गृहीता। व्याप्ति को तो गृहीता मानसीय वह्नि एवं सामान्य लक्षणाकृत्या। इतः परं पर्वतो वह्निमान् धूमात् इत्यत्रैव एकसत्त्वेपि द्वयं नास्ति इति न्यायेन अव्याप्तिः भवति। कथम् इति चेत् हेतुः धूमः, तदधिकरणं पर्वतः, तद्वृत्ति अभावः, वह्निघट उभयाभावः। अभावस्य प्रतियोगी वह्निघट उभयम् अप्रतियोगी साध्यं नाभूत् इति कृत्वा अव्याप्तिः तदवस्थैव। अस्याः अव्याप्तेः परिहाराय ग्रन्थकृता तत्र किमपि नोक्तं, परं दिनकर्याम् अभावेन व्यासज्यवृत्तिधर्मानवच्छिन्नत्वेन भाव्यम् इति तत्र लक्षणे परिष्कारः कृतः। एवं उभयाभावीय या हेत्वधिकरणवृत्ति अभावीया या प्रतियोगिता, सा प्रतियोगिता तया प्रतियोगितया व्यासज्यवृत्तिधर्मानवच्छिन्नत्वेन भाव्यम्। तथा सति लक्षणस्वरूपं व्यासजवृत्तिधर्मानवच्छिन्ना हेत्वधिकरणवृत्ति अभावीया या प्रतियोगिता, तादृश प्रतियोगी यत् साध्यं तत्सामानाधिकरण्यं हेतौ इति व्याप्तेः स्वरूपं। तथा सति अस्माभिः एकसत्त्वेपि द्वयं नास्ति इति न्यायानुगुणं यद् वह्निघट उभयाभावः गृहीत्वा या अव्याप्तिः प्रदर्श्यते, एतादृशः अभावः एव लक्षणघटकः न भविष्यति इति कृत्वा कीदृशः अभावः? तर्हि घटाभावः एव गृह्यते। घटाभावस्य प्रतियोगी घटः, अप्रतियोगी साध्यं वह्नि, तत्सामानाधिकरण्यं धूमे सत्त्वात् लक्षणसमन्वयः। एवं लक्षणस्वीक्रियमाणे अपि गुणवान् द्रव्यत्वात् इत्यत्र भवति अव्याप्तिः। कथम् इति चेत् हेतुः द्रव्यत्वं, हेत्वधिकरणं द्रव्यं, तद्वृत्ति अभावः, तत्तद् चालनीयन्यायेन तत्तद्गुणाभावः। अभावस्य प्रतियोगी तत्तद्गुणः अप्रतियोगी साध्यं नाभूत् इति कृत्वा अव्याप्तिः। इमाम् अव्याप्तिं परिजिहीर्षुः ग्रन्थकारः तत्र
प्रतियोगिता अवच्छेदकानुसरणं करोति। तत्र यथा तत्तद्वन्यमादाय हा भवद्भिः अव्याप्ति पूर्वं प्रदर्शिता एवं तत्र भवद्भिः उक्तं यत् समानाधिकरणयोरेव व्याप्तिः अस्माभिः गृह्यते तद्वदेव अत्रापि स्यात् कथं उत्तरान्तरं तर्हि अभावोऽपि वक्तुं शक्यते खलु सामानाधिकरण्येन तत्र अभावः अपि तथा समानाधिकरणे व्याप्तिः अस्माभिः गृहीता एवं। गुणवान् इत्यत्र विचारणीय अत्र कः भेदः अत्र कः भेदः अभावोऽपि हेत्वधिकरणं प्रदर्शयति द्रव्यत्वादित्यत्र हेत्वधिकरणवृत्ति नाम यत्र हेत्वधिकरणम् अत्र भेदः प्रतियोग्यनाधिकरणीभूतं इत्यादिकं तु निवेशः न कृतः। एक एव द्रव्यत्वं द्रव्यत्वम् इति एकः हेतुः। समानाधिकरणं न गृहीतुं शक्नुमः यत्र तत् एवम् एवं धूमः नाना अस्ति एवं पर्वतीयधूमः मानसीयधूमः इत्यादि तत्र एवं न वक्तुं शक्नुमः अतः उत्तरान्तरं तत्र अत्र द्रव्यत्वम् इति एक एव हेतुः अस्ति नाना हेतुः नास्ति इति कृत्वा एवं अस्याः अतिव्याप्तेः परिहाराय लक्षणस्वरूपम् इत्थं स्वीक्रियते ग्रन्थकृता हेत्वधिकरणवृत्ति अभावीय प्रतियोगितानवच्छेदकं यत्साध्यतावच्छेदकं तदवच्छिन्नसाध्यसामानाधिकरण्यं व्याप्तिः। अत्र हेतुः द्रव्यत्वं तदधिकरणं द्रव्यं तद्वृत्ति अभावः तत्तद्गुणाभावः अभावीय प्रतियोगिता तत्तद्गुणनिष्ठा प्रतियोगितावच्छेदकं शुक्लत्वं नीलत्वम् इत्यादिकम् अनवच्छेदकं साध्यतावच्छेदकं द्रव्यत्वत्वं एवं अनवच्छेदकं साध्यतावच्छेदकं गुणत्वं तदवच्छिन्नो गुणः तत्सामानाधिकरण्यस्य द्रव्यत्वे सत्त्वाल् लक्षणसमन्वयः। एवं लक्षणस्य स्वरूपम् इत्थं सञ्जातम् अस्माकं हेत्वधिकरणवृत्ति अभावीय प्रतियोगितानवच्छेदकं यत्साध्यतावच्छेदकं तदवच्छिन्नसाध्यसामानाधिकरण्यं व्याप्तिः इति। एतादृशलक्षणे स्वीक्रियमाणे सत्यपि रूपत्व व्याप्य जातिमद्वान् पृथिवीत्वात् इत्यत्र भवति अव्याप्तिः। कथम् इति चेत् हेतुः पृथिवीत्वं तदधिकरणं घटः तद्वृत्ति अभावः तत्तद्रूपाभावः चालनीयन्यायेन तत्तद्रूपो नास्ति इत्याकारक अभावः अभावस्य प्रतियोगी तत्तद्रूपः तत्तद्रूपं शुक्लत्वं शुक्लरूपं नीलरूपम् इत्यादिकं प्रतियोगिता तत्तद् रूपनिष्ठा प्रतियोगितावच्छेदकं शुक्लत्वं नीलत्वं पीतत्वं हरितत्वं कपिशत्वं तदेव अस्माकं साध्यतावच्छेदकम् अस्ति। यतोहि साध्यम् अस्माकम् अस्ति रूपत्व व्याप्य जातिमत् एवञ्च तत्र साध्यतावच्छेदकं भवति रूपत्व व्याप्य जातयः रूपत्व व्याप्य जातयः एव अस्माकं शुक्लत्व नीलत्व पीतत्व हरितत्व इत्यादयः। साध्यतावच्छेदकं रूपत्व व्याप्य जातिमत्वं एवं भविष्यति न रूपत्व व्याप्य जाति मदेव रूपत्व व्याप्य मत्ता एव रूपत्व व्याप्य जाति। कथं कः नियमः अस्ति न रूपत्व व्याप्य जातिमत्वं रूपत्व व्याप्य जातिरेव अत्र भवद्भिः उक्तं तत्र नियमः एवं मतुबन्ताद् विहितः भावप्रत्ययः प्रकृत्यर्थं गमयति इति नियमेन तत्र साध्यतावच्छेदिक अस्माकं रूपत्व व्याप्य जातयः एव सञ्जाता अनवच्छेदकं साध्यतावच्छेदकं नाभूत् इति कृत्वा अव्याप्तिः। अस्याः अव्याप्तेः परिहाराय यतोहि इदं विशिष्टसाध्यतावच्छेदकस्थलमस्ति इति कृत्वा तत्र अस्याः अव्याप्तेः परिहाराय तत्र मार्गद्वयं प्रदर्शितम्। अत्र विशिष्टसाध्यकस्थले साध्यतावच्छेदकं परम्परया ग्राह्यं परम्परासम्बन्धश्च स्वाश्रयाश्रयत्वरूपः स्वाश्रयाश्रयत्वरूपः स्वं रूपत्व व्याप्य जातित्वं तदाश्रयः रूपत्व व्याप्य जातयः तदाश्रयः रूपत्व व्याप्य जातिमत् इत्यत्र। तर्हि हेतुः अस्माकं पृथ्वीत्वं हेत्वधिकरणं हेत्वधिकरणः घटः तद्वृत्ति अभावः चालनीयन्यायेन तत्तद्रूपाभावः अभावीय प्रतियोगिता तत्तद्रूपनिष्ठा अभावितीय प्रतियोगितावच्छेदकं शुक्लत्वं नीलत्वं पित्तत्वम् इत्यादिकम् अनवच्छेदकं साध्यतावच्छेदकं परम्परया स्वाश्रयाश्रयत्वसम्बन्धेन रूपत्व व्याप्य जातिमत्वं तदवच्छिन्ना रूपत्व व्याप्य जातित्वं तदाश्रयः रूपत्व व्याप्य जाति तदाश्रयं रूपत्व व्याप्य जातिमत् इत्यत्र तत्
समानाधिकरणं तत् समानाधिकरण्यं पृथ्वीत्वे सत्त्वात् लक्षणसमन्वयः। अत्र एवं चिन्त्यते युष्माभिः तत्र रूप साध्यतावच्छेदकं परम्परया गृह्यते। अस्माभिः अपि अत्र यद् हेत्वधिकरणवृत्तीयः अभावः तद् अस्माभिः अपि परम्परया गृह्यते स्वाश्रयाश्रयत्वसम्बन्धेनैव। कथं तथापि दोषः न भवति। कथम् इति चेत् हेतुः पृथ्वीत्वं तदधिकरणं घटः तद्वृत्ति अभावः तत्तद् रूपाभावः रूपाभावस्य प्रतियोगी तत्तद् रूपं प्रतियोगितावच्छेदकं तत्तद् रूपत्वं प्रतियोगितावच्छेदकम् अस्माभिः स्वाश्रयाश्रयत्वसम्बन्धेन गृह्यते। तदानीमपि तत्तद् रूपत्वत्वं भवति तत्तद् रूपत्वत्वं भवति। अनवच्छेदकं साध्यतावच्छेदकं किम् अस्ति अस्माकं रूपत्वव्याप्यजातित्वं तत्तद् रूपत्वत्वम् एवं रूपत्वव्याप्यजातित्वम् उभयमपि भिन्नम् अस्ति इति कृत्वा अनवच्छेदकमेव साध्यतावच्छेदकम् अभूत् तदवच्छिन्नं परम्परया सम्बन्धेन स्वाश्रयाश्रयत्वसम्बन्धेन रूपत्वव्याप्यजाति मद् इत्यत्र प्रतियोगितावच्छेदकं किं जातं रूपत्वत्वं स्वाश्रयाश्रयत्वं स्वं रूपत्वत्वं तदाश्रयः रूपत्वं तदाश्रयः रूपम् एवं अतः प्रतियोगितावच्छेदकं रूपं प्रतियोगितावच्छेदकं रूपं न भवति प्रतियोगितावच्छेदकं रूपत्वम् एवं। इतोपि द्वितीयः मार्गः प्रदर्श्यते। तत्र प्रतियोगितावच्छेदकतानवच्छेदकं यत् साध्यतावच्छेदकतावच्छेदकं तदवच्छिन्नावच्छिन्न साध्यसामानाधिकरण्यं व्याप्तिः इति व्याप्तेः स्वरूपं स्वीक्रियते। तथा सति लक्षणस्वरूपं भवति हेत्वधिकरणवृत्ति अभावीय प्रतियोगितावच्छेदकता नवच्छेदकं यत् साध्यतावच्छेदकतावच्छेदकं तदवच्छिन्नावच्छिन्न साध्यसामानाधिकरण्यं व्याप्तिः। लक्षणसमन्वयस्य प्रकारश्चेत्थं हेतुः पृथ्वीत्वं तदधिकरणं घटः तद्वृत्ति अभावः तत्तद्रूपाभावः अभावस्य प्रतियोगी तत्तद्रूपत्वं प्रतियोगिता तत्तद्रूपनिष्ठा प्रतियोगितावच्छेदकं रूपत्वं प्रतियोगितावच्छेदकतावच्छेदकं तत्तद्रूपत्वत्वं प्रतियोगितावच्छेदकता अनवच्छेदकं साध्यतावच्छेदकतावच्छेदकं रूपत्वव्याप्यजातिमत्वं तदवच्छिन्ना रूपत्वव्याप्यजातयः एवञ्च तदवच्छिन्नं रूपत्वव्याप्यजातिमद् इत्यत्र तत्सामानाधिकरण्यं पृथ्वीत्वे सत्त्वात् लक्षणसमन्वयः। एवं लक्षण स्वीक्रियमाणे सति अपि एवं लक्षण स्वीक्रियमाणे अपि द्रव्यं गुणकर्माण्यत्वविशिष्टसत्त्वात् इत्यत्र भवति अव्याप्ति। कथम अव्याप्ति भवति इति चेत् हेतुः गुणकर्माण्यत्वविशिष्टसत्ता गुणकर्माण्यत्वविशिष्टसत्ता द्रव्ये एव तिष्ठति एवं च नातिरिच्यते इति न्यायेन अत्र अव्याप्तिः भवति। एवं हेतुः गुणकर्माण्यत्वविशिष्टसत्ता तदधिकरणं यतोहि विशिष्टं शुद्धां नातिरिच्यते इति न्यायानुगुणम् अत्र विशिष्टसत्ता शुद्धसत्ता यतोहि गुणद्रव्ये एवं च कर्मणि तिष्ठति इति कृत्वा विशिष्टसत्ता अपि तत्र गुणे अस्माभिः विशिष्टसत्तायाः अधिकरणम् अस्माभिः गुणः इति धर्तुं शक्यते। तद्वृत्ति अभावः गुणाभावः तद्वृत्ति अभावः स्थलं गुण साध्यं किमस्ति अनुमानः कारः कः साध्याभावाधिकरणं अनुमानः कारः कः द्रव्यं गुणकर्माण्यत्वविशिष्टसत्त्वात् आचार्य तत्र द्रव्यत्वाभावः इति स्वीकुर्वन्तु एवं द्रव्यं गुणकर्माण्यत्वविशिष्टसत्त्वात् हेतुः विशिष्टसत्ता हेत्वधिकरणं गुणः तद्वृत्ति अभावः द्रव्याभावः द्रव्याभावस्य प्रतियोगी द्रव्यं प्रतियोगिता द्रव्यनिष्ठा साध्यं किमस्ति अत्र द्रव्यत्वं एवं द्रव्यत्वाभावस्य प्रतियोगी द्रव्यत्वं प्रतियोगिता द्रव्यत्वनिष्ठा प्रतियोगितावच्छेदकं द्रव्यत्वत्वम् अनवच्छेदकं साध्यतावच्छेदकं नाभूत् साध्य इति कृत्वा अव्याप्तिः।
अस्याः अव्याप्तेः परिहाराय हेत्वधिकरणम् अर्थात् हेतुनिष्ठ आधेयता निरूपित अधिकरणतावत् तत्र हेतुनिष्ठ आधेयतायाम् अस्माभिः अनुलिप्यमान जात किम् आगच्छति द्रव्यत्वं भविष्यति आगच्छति तदेव साध्यतावच्छेदः साध्यम् इति द्रव्यत्वं साध्यं द्रव्यत्वं साध्यता साध्यं द्रव्यत्वम् अस्ति साध्यतावच्छेदकं द्रव्यत्वम् अस्ति नाकाव्य तदा हेतुनिष्ठ अधेयतायां हेतुतावच्छेदक धर्मस्य निवेशः क्रियते एवं तदा सति लक्षणस्वरूपं भवति हेतुतावच्छेदकावच्छिन्न हेतुनिष्ठ आधेयता निरूपित अधिकरणतावत् वृत्ति अभावीय प्रतियोगिता नवच्छेदकं यत् साध्यतावच्छेदकं तदवच्छिन्न साध्यसामानाधिकरण्यं व्याप्तिः इति लक्षणस्य समन्वयः इत्थं स्वरूपमासीत् द्रव्यं गुणकर्माण्य विशिष्टसत्वात् हेतुः विशिष्टसत्ताधिकरणं द्रव्य न भविष्यति एवं हेतुः गुणकर्माण्यत्व विशिष्टसत्ता हेत्वधिकरणं विशिष्टं शुद्धान् नातिरिच्यते इति न्यायानुगुणम् अस्माभिः स्वीक्रियते पूर्वम् अस्माभिः स्वीकृतमासीत् गुणः तद् धर्तुं न शक्यते यतोहि हेत्वधिकरणम् अस्माभिः हेतुनिष्ठ आधेयता कीदृशी स्यात् तर्हि हेतुतावच्छेदकावच्छिन्ना स्यात् अत्र हेतुः विशिष्ट गुणकर्माण्यत्व विशिष्ट सत्ता इति अस्ति तर्हि हेत्वधिकरणं सत्तात्वावच्छिन्ना विशिष्टसत्तात्वावच्छिन्ना विशिष्टसत्ता एव भवति न तु शुद्धसत्ता तस्य अधिकरणम् इदानीं गुणः अस्माभिः ग्रहीतुं न शक्यते तर्हि किं भवति इति कृत्वा द्रव्ये वर्तमानः अभावः घटाद्यभावः अभावस्य प्रतियोगिः घटः अप्रतियोगी प्रतियोगिता घटनिष्ठा प्रतियोगितावच्छेदकं घटत्वम् अनवच्छेदकं साध्यतावच्छेदकं द्रव्यत्वं तदवच्छिन्नं द्रव्यत्वं तत्सामानाधिकरण्यं गुणकर्माण्यत्वविशिष्टसत्तायां सत्वात् लक्षणसमन्वयः नास्ति अव्याप्तिः एवं लक्षणस्य स्वरूपं संजातम् अस्माकं हेतुतावच्छेदकावच्छिन्न हेतुनिष्ठ आधेयता निरूपित अधिकरणतावद् वृत्ति अभावीय प्रतियोगितानवच्छेदकं यत् साध्यतावच्छेदकं तदवच्छिन्न साध्यसामानाधिकरण्यं व्याप्तिः इति एतादृशे लक्षणे स्वीक्रियमाणे सत्यपि पर्वतो वह्निमान् धूमात् इत्यत्र प्रसिद्धस्थले एव अव्याप्तिः कथम् इति चेत् हेतुः धूमत्वावच्छिन्नो धूमः हेतुः तदधिकरणं पर्वतः न तदधिकरणं धूमावयवः तद्वृत्ति अभावः वह्नि नास्ति इति अकारः वन्यभावः वन्यभावस्य प्रतियोगी वह्निः प्रतियोगिता वह्निनिष्ठा प्रतियोगितावच्छेदकं वह्नित्वम् अनवच्छेदकं साध्यतावच्छेदकं नाभूत् इति कृत्वा सद्हेतुस्थले लक्षणस्य अस्य असञ्चारात् अव्याप्तिः अस्याः अव्याप्तेः परिहाराय संबंधस्य निवेशः क्रियते तदा सति लक्षणस्वरूपं हेतुतावच्छेदकसम्बन्धावच्छिन्न हेतुतावच्छेदकावच्छिन्न हेतुनिष्ठ आधेयता निरूपित अधिकरणतावद् वृत्ति अभावीय प्रतियोगितानवच्छेदकं यत् साध्यतावच्छेदकं तदवच्छिन्न साध्यसामानाधिकरण्यं व्याप्तिः इति अत्र हेतुः अस्माकं हेतुनिष्ठ आधेयता कीदृशी स्यात् तर्हि हेतुतावच्छेदकसम्बन्धावच्छिन्ना हेतुः येन सम्बन्धेन पक्षे अभिमतः सः हेतुतावच्छेदकसम्बन्धः अत्र हेतुः धूमः सः पक्षे पर्वते संयोगसम्बन्धेन अभिमतः इति कृत्वा संयोगसम्बन्धः हेतुतावच्छेदकः संयोगसम्बन्धावच्छिन्न धूमत्वावच्छिन्न धूमनिष्ठ आधेयता निरूपित अधिकरणता भवति पर्वते धूमावयवे नास्ति यतोहि तत्र संयोगसम्बन्धावच्छिन्न धूमत्वावच्छिन्न धूमनिष्ठा अधेयता निरूपिताधिकरणता अस्ति समवायसम्बन्धावच्छिन्ना अस्ति न तु संयोगसम्बन्धावच्छिन्ना हेतुतावच्छेदकसम्बन्धः अस्माकं संयोगसम्बन्धः तर्हि संयोगसम्बन्धावच्छिन्न धूमत्वावच्छिन्न धूमनिष्ठादेयता निरूपित अधिकरणतावत् भवति पर्वतः तद्वृत्ति अभावः घटाभावः घटाभावस्य प्रतियोगी घटः प्रतियोगिता घटनिष्ठा प्रतियोगितावच्छेदकं घटत्वम् अनवच्छेदकं साध्यतावच्छेदकं वह्नित्वं तदवच्छिन्नो वह्निः तत् सामानाधिकरण्यं धूमे सत्वात् लक्षणसमन्वयः तथा सति अस्माकं लक्षणस्वरूपं सञ्जातम् एतावता
हेतुतावच्छेदक संबंधावच्छिन्न हेतुतावच्छेदकावच्छिन्न हेतुनिष्ठ आधेयता निरूपित अधिकरणता वद वृत्ति अभावीय प्रतियोगिता नवच्छेदकम यत् साध्यतावच्छेदकम तदवच्छिन्न साध्य सामानाधिकरण्यं व्याप्तिः इति। एतादृशे लक्षणे स्वीक्रियमाणे सत्यपि वृक्षः कपिसंयोगी एतद्वृक्षत्वात् इत्यत्र भवति अव्याप्तिः। यतोहि एतद्वृक्षत्वमपि एतद्वृक्षे तिष्ठति कपिसंयोगोऽपि एतद्वृक्षे अस्ति इति कृत्वा सद्हेतु अयं सद्हेतौ लक्षणस्य अस्य असञ्चारात् अव्याप्तिः। कथम् असञ्चारः इति चेत् हेतुः एतद्वृक्षत्वं तदधिकरणं कीदृशं ग्राह्यम् इति चेत् पूर्वम् एव उक्तमस्ति हेतुतावच्छेदक संबंधावच्छिन्न हेतुतावच्छेदक धर्मावच्छिन्न इति तु मनसि धृत्वा एव अग्रे लक्षणस्य सञ्चारः क्रियते। तर्हि हेतुः एतद्वृक्षत्वं तदधिकरणम् एतद्वृक्षः तद्वृत्ति अभावः यतोहि शाखावच्छेदेन तत्र कपिसंयोगः अस्ति परन्तु मूलावच्छेदेन कपिसंयोगाभावः अस्माभिः ग्रहीतुं शक्यते। तत्र संयोग संबंध संयोग संबंधेन एव प्राप्यते एव अव्याप्तिः। तर्हि अभावीय प्रतियोगिता कपिसंयोगनिष्ठा अभावीय प्रतियोगिता कपिसंयोगनिष्ठा प्रतियोगितावच्छेदकं कपिसंयोगत्वम् अनवच्छेदकं साध्यतावच्छेदकं नाभूत् तदेव साध्यतावच्छेदकम् अपि साध्यतावच्छेदकम् अस्ति इति कृत्वा अव्याप्तिः। अस्याः अव्याप्तेः परिहाराय ग्रन्थकृता कथित तत्र उक्तम् अभावेन प्रतियोगी व्यधिकरणेन भाव्यम्। तथा सति प्रतियोगी लक्षणस्य स्वरूपं भवति प्रतियोगी व्यधिकरण अथ च हेत्वधिकरणीभूत हेत्वधिकरण हेतुतावच्छेदक संबंधावच्छिन्न हेतुतावच्छेदकावच्छिन्न हेतुनिष्ठ आधेयता निरूपित अधिकरणता वद वृत्ति अभावीय प्रतियोगिता अनवच्छेदकं यत् साध्यतावच्छेदकं तदवच्छिन्न साध्य सामानाधिकरण्यं व्याप्तिः। कथं अव्याप्तेः परिहारः इति चेत् हेतुः एतद्वृक्षत्वं तदधिकरणम् एतद्वृक्षः तद्वृत्ति अभावः कपिसंयोगाभावः कपिसंयोगाभावः अस्ति परन्तु एतादृश अभावः न लक्षणघटकः यतोहि प्रतियोगी समानाधिकरणः कपिसंयोगाभावस्य प्रतियोगी कपिसंयोगः सोऽपि एतद्वृक्षे अस्ति एवं कपिसंयोगाभावः अपि एतद्वृक्षे एव अस्ति इति कृत्वा एतादृश अभावः न लक्षणघटकः। कीदृश अभावः इति चेत् तर्हि घटाभावः घटाभावस्य प्रतियोगी घटः प्रतियोगिता घटनिष्ठा प्रतियोगितावच्छेदकं घटत्वम् अनवच्छेदकं साध्यतावच्छेदकं कपिसंयोगत्वं तदवच्छिन्नः कपिसंयोगः तत्समानाधिकरणस्य एतद्वृक्षत्वे सत्त्वात् लक्षणसमन्वयः। पुनः द्विवादने